मान्याः आत्मीयाः अभिवादनम्। निःशेषसप्ताहस्य परिश्रान्तिम् अपनीय नवस्फूर्तिम् आदातुं प्रस्तूयते संस्कृतज्ञानविज्ञानयुता वार्तावली। अहमस्मि सञ्जयः। अहमस्मि ऋचा। अद्यतन कार्यक्रमस्य मुख्य बिन्दवः सन्ति छायाङ्कनकर्तुः स्वर्गीय कुलवन्तरायस्य दुर्लभचित्राणां प्रदर्शनीवृत्तं, संस्कृतकाव्यशास्त्रसम्बद्धेन कविना अम्बर बहराइची महोदयेन सह संवादः, भोजनविधेः च वैज्ञानिकमहत्त्वम्। मा विस्मर, अद्य तु गीतस्पर्धा विजेतुः नामापि घोषणीयम्। स्मरामि तदपि, नूनम् इदमपि समावेश्यते। सत्यम् अहिंसां चैव आयुधरूपेण अङ्गीकुर्वाणस्य राष्ट्रपितुः महात्मा गान्धिनः धरती के लाल इति रूपेण लोकप्रकीर्तितस्य श्री लाल बहादुर शास्त्रिणश्च पावनीं जयन्तीम् आलक्ष्य समग्रमपि राष्ट्रं ताभ्यां शतशो नमनं श्रद्धा सुमनाञ्जलिं च समार्पयत् गतदिने। संजय, वेत्सि किम्? सत्यस्य अहिंसायाः च मार्गः मानवतायाः यथार्थमार्गः विद्यते। सत्यं विना शिवस्य कल्पना नैव भवति। अस्माकम् अद्यतनं सुभाषितमपि अहिंसानुकरणम् एव शिक्षयति। अहिंसा सर्वश्रेष्ठ धर्म है, अहिंसा सर्वश्रेष्ठ आत्मसंयम है, अहिंसा सर्वोत्तम दान है और अहिंसा ही सर्वोत्तम तप है। Non-violence is the supreme religion, the highest self-restraint, the best act of charity and the biggest penance. सत्यं हिंसया केवलं धनसम्पत्तयः जेतुं शक्यन्ते, किन्तु मानवानां चेतांसि विजेतुं सत्यम् अहिंसा चैव समीचीनशस्त्ररूपम्। सम्प्रति प्रस्तूयन्ते विविध राष्ट्रीय अन्ताराष्ट्रीयान्विताः प्रवाही वार्ताः। प्रधानमंत्री श्री नरेंद्र मोदी न्यूयॉर्क नगरे अमेरिकीय राष्ट्रपतिं बराक ओबामा वर्यं ब्रिटेन देशीय प्रधानमन्त्रिणं डेविड कैमरन वर्यं च सम्मिल्य द्वाभ्यां नेतृभ्यां सह पृथक् पृथक् द्विपक्षीय विषयान् चर्चितवान्। अनेन सहैव डिजिटल इंडिया इत्याख्य स्वप्नं साकारयितुम् असौ फेसबुक, एप्पल, गूगल, माइक्रोसॉफ्ट सहित नैकाधुनिक तंत्र समवायाधिकारिभिः सार्धमपि मेलनं विहितवान्। बिहार विधानसभा निर्वाचनमुद्दिश्य भाजपा दलं समेत्य सर्वैः दलैः स्वीयोद्घोषणापत्रं निर्गतीकृतम्। निर्वाचनायोगेन राजदाध्यक्षो लालू यादवः, भाजपा नेता सुशील कुमार मोदी च निर्वाचनाचार संहितोल्लंघन प्रकरणे संसूचितौ। मुम्बईस्थ विशिष्ट मकोका न्यायालयेन 2006 ख्रीष्टाब्दे परिघटितं रेलयान विस्फोट प्रकरणमुद्दिश्य 5 दोषिणः मृत्युदण्डाय, 7 दोषिणश्च आजीवन कारावासाय विनिर्णीताः। अस्मिन् विस्फोट प्रकरणे 88,100 संख्याकाः हताः, 39,800 संख्याकाश्च व्रणिताः अभवन्। रक्षामन्त्रिणा मनोहर पर्रिकरेण मुम्बई नौसैन्य जल प्रांगणे INS कोच्चि इत्याख्यो युद्धक जलपोतः राष्ट्राय समर्पितः। मुम्बई नगरस्य मझगांव जलपोत निर्माण समवायेन जलपोतस्यास्य विनिर्माणं विहितम्। भारतीय नौसेना युद्धपोतोऽयं नवीनतमास्त्रयुक्तो नवप्रौद्योगिकी संयुतश्च विद्यते। भारतीयोपग्रहस्य एस्ट्रोसैट इत्यस्य PSLV-30 इत्येतेन यानेन सफलतया प्रक्षेपणं जातम्। अनेन यानेन एस्ट्रोसैट इत्येनम् अतिरिच्य वैदेशिकाः अपि 6 उपग्रहाः प्रक्षिप्ताः। भारतीय रिजर्व बैंक द्वारा चतुर्थ्यां द्विमासिक मौद्रिक नीति समीक्षा गोष्ठ्यां कुसीदमितौ 50 आधाराङ्कानाम् अवमूल्यनं विहितम्। अनेन निक्षेपमितिः प्रत्यावर्ति निक्षेपमितिश्च 0.5% यावन् न्यूनी जाते। इदानीं द्वयोः स्तरः क्रमशः 7.7%, 6% सन्तिष्ठते।
आकाशे तदा अद्भुतमेकं खगोलीयं परिदृश्यं दृष्टिपथम् आयातं यदा चन्द्रग्रहणावसरे सम्पूर्णोऽपि चन्द्रः रक्तवर्णेनाभिरञ्जितोऽभिलक्षितः। एतादृशी खगोलीय परिघटना 82-19 ख्रीष्टाब्दे जाता आसीत्। पुनश्चैवं 33-2000 ख्रीष्टाब्दे एव परिलक्षयिष्यते। अमेरिकादेशस्य ओरेगोन् राज्यस्य एकस्मिन् महाविद्यालये गोलिकाप्रहरणकर्तुः एकस्य विक्षिप्ततया गोलिकावृष्टिकारणात् अनुमानतः 13 संख्याकाः जनाः मृताः, 20 संख्याकाश्च व्रणिताः। एतत् दुर्घटनानन्तरं गोलिकाप्रहरणकर्ता आरक्षिभिः निगृहीतः। उत्तराखण्डस्य हरिद्वार जनपदस्य देवसंस्कृतिविश्वविद्यालयेन अन्ताराष्ट्रियं सम्मेलनमेकं समायोजितम्। अत्र अध्यात्मयोग भारतीयसंस्कृत्याधृताः विशिष्टकार्यक्रमाः सम्प्रदर्श्यन्ते। सम्मेलनेऽस्मिन् देशविदेशतः नैके जनाः प्रतिभागित्वम् आवहन्तो वर्तन्ते। केन्द्रप्रशासनेन संस्कृतभाषां सरलातिसरलतया सम्प्रस्तोतुम् आधुनिकतन्त्रसाहाय्येन प्रसारयितुं च प्रेरितम्। राष्ट्रियसंस्कृतसंस्थानस्य 5मं दीक्षान्तसमारोहं सम्बोधयन्ती मानवसंसाधनविकासमन्त्री स्मृति जुबिन इरानी प्रख्यापितवती यत् सरलसंस्कृतं व्यवहृत्य अन्तर्जालसौविध्यं च प्रयुज्य देशस्य प्रतिग्रामं प्रतिकोणं यावत् संस्कृतशिक्षाप्रचारो भवितुं शक्यते। यदि संस्कृतभाषया लोकभाषया भवितव्यं तर्हि सरल मानक संस्कृतस्य सिंपल स्टैंडर्ड संस्कृत इतस्य वर्धनं करणीयं भवेत्। तद्भावे संस्कृत भाषा केवलं पंडित भाषा रूपेण तिष्ठेत्, ग्रंथेषु केवलं तिष्ठेत्। राष्ट्रपितुः महात्मा गान्धिनः जयन्ती तु गतदिने एव सम्पन्ना। महात्मा एषः विविध पुस्तकैः, चित्रैः, चलचित्रैः, नानाविधमाध्यमैः च सर्वविदितः अस्त्यैव। तथापि तदीय जीवनप्रकाशकानि दुर्लभचित्राणि साम्प्रतं प्रदर्शन्याम् एकस्यां सङ्कलितानि, सर्वेभ्यश्च सुलभानि। एनामेव प्रदर्शनीम् अधिकृत्य वृत्तमेकं प्रस्तूयते। दिल्ली मेट्रो रेल निगमेन इंडिया हैबिटेट सेंटर इति संस्थया सह संयुज्य गांधी इन द मेट्रो नाम्नी चित्रप्रदर्शनी जोरबाग मेट्रो स्थानके आयोजितास्ति। मेट्रो निगमेन महात्मा गान्धिनं प्रति स्वीय श्रद्धाञ्जलयः प्रदीयन्ते। प्रथितछायाचित्रकारेण स्वर्गीय रॉय कुलवन्तेन प्राक्तनशताब्दे 43-40 च दशाब्दद्वये इमानि सुदुर्लभानि चित्राणि छायाङ्कितानि आसन्। राष्ट्रपित्रा महात्मा गान्धिना स्वच्छताविषये, दक्षताविषये च परिकल्पितस्वप्नान् साकारयन्ती इयं प्रदर्शनी आबालवृद्धेभ्यः सर्वेभ्यः अतितरां प्रेरणादायिनी। The DMRC is keen to promote visual culture, knowledge of history in this city. And for the photographer Aditya Arya and for me as a historian, this is a wonderful opportunity to show some rare photographs to people who pass through that metro station. These are quite remarkable photographs. Now, the point of these photographs is that they often tell you things which words and texts cannot. Have a look, for example, at this photograph. Look at the way Patel and Nehru are drawn towards Gandhi, as if the Mahatma has a kind of magnetic pull. एतदतिरिच्य प्रदर्शनी द्रष्टृभ्यः यात्रिभ्यः 2 मासपर्यन्तं प्रतिदिवसम् 1000 संख्याकानि महात्मा गान्धी सम्बद्धानि पोस्ट कार्ड चित्राणि प्रदास्यन्ते इति तु नूनं हर्षास्पदम्। गान्धी इन द मेट्रो इति नाम्नीं चित्ताकर्षिणीं चित्रप्रदर्शनीम् इमां विलोक्य नूनं सर्वैरेव आनन्दानुभूतिः अधिगम्या। छायाङ्कनकारेण विजयकुमारचन्देलेन सह अहं सिद्धिदात्री भारद्वाजः, डीडी न्यूज़, नवदिल्ली। सम्प्रति त्रिज्याप्रभागं प्रति अग्रेसरामः। संस्कृतसाहित्यम् अलौकिकं वर्तते।
अत्र शास्त्रस्य नैकाः विधाः दृश्यन्ते। अद्य वयं साहित्य अकादमी सम्मान सभाजितम् अंबर बहराइची महोदयं मिलामः। अनेन खलु संस्कृते शायरी इति नूतन काव्यविधा प्रवर्तिता। संस्कृत काव्यशास्त्रम् अधिकृत्य कार्यमाचरतां विदुषां सूचिः विरच्यते चेत् अंबरः बहराइची तत्र मूर्धन्यो वर्तिष्यते। अंबरः बहराइची यथार्थतः बहुमुख प्रतिभा संपन्नः गंगा जमुनी इति सम्मिश्र संस्कृतेश्च प्रतीकरूपः परिज्ञायते। अमुना उर्दू हिंदी अवधी भाषासु काव्यलेखनं कृतं, कतिपय पुस्तकानि अनूदितानि, पैगंबर मुहम्मद साहबं महात्मा बुद्धं च विषयीकृत्य पुस्तकानि लिखितानि। तथापि वस्तुतस्तु असौ संस्कृत विद्वद् रूपेण विख्यायते। ये जो किताब है हमारी, ये संस्कृत शेरियात, इसमें हर उसमें यानी रस सिद्धांत भी है, वक्रोक्तिका भी है, अलंकार शास्त्र भी है, तो ये और रीति शास्त्र भी है। तो इन सब पे मैंने लिखा और उसके जो मिसालें थीं वो उर्दू में दी हमने। अंबरः बहराइची काव्य परंपरान्विते परिवारे जातः। तस्य पिता लब्ध प्रतिष्ठः कविः। अंबरः कथयति यल्लोकसेवा परीक्षायै पूर्वोपकल्पन प्रसंगे प्राचीन भारतीय सभ्यतायाः अध्ययनात् प्रभृत्येव तेन संस्कृत काव्यशास्त्रम् अध्येतुं संकल्पितमासीत्। मैं सिविल सर्वेंट था और कॉम्पिटिशन्स में मेरे सब्जेक्ट्स जो थे वो एंशिएंट इंडियन कल्चर, इंडियन फिलॉसफी और एंशिएंट हिस्ट्री, ये हमारे सब्जेक्ट्स हुआ करते थे। तो उससे जो हमने मुताला किया तो उससे उसके असरात थे और वहीं से मुझे तहरीक मिली कि आगे चल करके मुझे संस्कृत पोइटिक्स पे, संस्कृत काव्यशास्त्र पे किताबें लिखनी हैं, क्योंकि उर्दू में ऐसी कोई किताबें थी नहीं। तो बाद में हमने 5 किताबें लिखी और एक बहुत बड़े आचार्य हुए हैं आनंदवर्धन, जो कश्मीरी थे, उनकी किताब धुन्यालोक है, उसका तर्जुमा मैंने उर्दू में किया। अंबरेण संस्कृते काव्यसर्जनं तु न कृतं, परन्तु तस्य काव्यविधा कालिदासस्य काव्यदर्शनाभ्याम् अतितरां प्रभाविता इति तस्य अभिमतम्। कालिदास का असर मेरे ऊपर ज़्यादा रहा। कालिदास की जो किताबें थीं उसका बहुत ही माइन्यूट हमने मुताला किया था और तो उसके असरात मेरी शायरी पे भी आए। अच्छा, कालिदास का जो मेघदूत है उसका भी तर्जुमा मैंने किया। उर्दू फारसी चेति उभयभाषयोः काव्यं संस्कृतेन सुबहु प्रभावितम् इति तस्य मतम्। हमारी उर्दू शेरियात है वो उससे मुतासिर हुई है, क्योंकि उर्दू की जड़ें संस्कृत में भी हैं, तो उससे वो शेरियात से भी पर्शियन शेरियात और संस्कृत शेरियात, उससे हमारा उर्दू शेरियात जो है वो भी मुतासिर हुआ है। सूखी टहनी पर हरियल इत्याख्य कविता संकलनार्थं गतशताब्दीये 80तमे वर्षे अंबरः बहराइची साहित्य अकादमी पुरस्कारेण सम्मानितः। स्वीय लेखन्या अंबरः बहराइची गंगा जमुनी सम्मिश्र संस्कृतेः सुमनोहर स्नेह कुसुमानि विकिरति। स्नेहदानरूपं मार्गक्रमणमिदं सुखेनैव प्रवर्तिष्यते इति आशास्महे। वार्ताकक्षीय विवरणं डीडी न्यूज़। संस्कृतमपि नूनं क्षणे क्षणे नवतामुपैति। संजय, किं त्वं भोजनसमये दत्तचित्तो वर्तसे उत वा दूरभाषे सम्भाषणपरो भवसि? दूरभाषस्तु प्रयुज्यते एव भोजनसमये। इदमेव चित्रम् अद्यत्वे सर्वत्र दृश्यते। नूनं वयम् अस्मदीय परम्पराः एव विस्मरामः इति प्रतीयते। पश्यतु, अत्र विशुद्धा भोजनपद्धतिस्तु बालद्वयेन विशदीक्रियते। नमो नमः। आवयोः गुरुः
भारतस्य भोजनस्य पद्धतिम् आवां वर्णितवान्। अस्माभिः कथं कुत्र कतिवारं भोजनं करणीयम् इति सः व्याख्यानं कृतवान्। वयम् एतां पद्धतिं मम गृहे अनुसरितुं यतामहे। वयं भूमौ पद्मासने उपविश्य हस्तेन भोजनं खादामः। पद्मासनात् अहं किञ्चिदेव ओदनं खादामि। सः इतोपि ओदनं न स्वीकरोति। भोजनस्य आरम्भे वयं मन्त्रं वदामः। ब्रह्मार्पणं ब्रह्मभिः ब्रह्मणो ब्रह्म। भोजनसमये वयं सर्वे मौनं भवामः। दूरदर्शनं न पश्यामः, दूरवाणीं न कुर्मः, पुस्तकं न पठामः, जल्पनं न कुर्मः। नेत्रेपिदानं कृत्वा वयं मौनेन खादामः। अस्मिन् समये वयं भोजनस्य रुचिम् एव चिन्तयामः। भोजनस्य अन्ते वयं हस्तप्रक्षालनं कुर्मः। अनन्तरं वज्रासने उपविश्य भूषणमुद्रां कृत्वा इति निमेषद्वयपर्यन्तं भवामः। अतः जीर्णं सम्यक् भवति। यद्यपि एषा पद्धतिः पश्चिमपद्धत्याः अपेक्षया भिन्ना अस्ति, तथापि भवन्तः एकवारम् एव एतां पद्धतिं यतन्ताम् आनन्दः अनुभवः भविष्यति इति आवयोः अभिप्रायः। धन्यवादः। नमो नमः। इतः परं मयापि भोजनसमये दूरदर्शनं न द्रष्टव्यं, न चैव वा दूरवाणी प्रयोज्या। भवद्भिरपि एवमेव आचरणीयम्। अधुना तावत् भवन्तः सर्वे सरलतया संस्कृतसम्भाषणक्षमाः भवेयुः इत्येतदर्थं शिक्षयति यशी महोदया खेलक्रमे संस्कृतशिक्षणम्। अभिवादनम। 2 अक्टूबर को हम सब ने गांधी जयंती के अवसर पर महात्मा गांधी को अपनी श्रद्धांजलि अर्पित की। तो आइए आज हम गांधी जी के बारे में ही जानकारी प्राप्त करते हैं। किम त्वं जानासि महात्मा गांधी कुत्र निवसति स्म? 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 निवसति स्म अर्थात रहते थे। सः पोरबन्दरे निवसति स्म। तस्य गृहस्य नाम कीर्तिमहल इति अस्ति। सः पोरबन्दरे निवसति स्म। तस्य गृहस्य नाम कीर्तिमहल इति अस्ति। सः पोरबन्दरे निवसति स्म। तस्य गृहस्य नाम कीर्तिमहल इति अस्ति। जानन्ति किं भवन्तः महात्मा गान्धिनः व्यवसायः कः आसीत्? जानन्ति किं भवन्तः महात्मा गान्धिनः व्यवसायः कः आसीत्? जानन्ति किं भवन्तः महात्मा गान्धिनः व्यवसायः कः आसीत्? आम्, सः एकः अधिवक्ता आसीत्। तस्य पठनपाठनम् इंग्लैण्ड् देशे अभवत्। आम्, सः एकः अधिवक्ता आसीत्। तस्य पठनपाठनम् इंग्लैण्ड् देशे अभवत्। आम्, सः एकः अधिवक्ता आसीत्। तस्य पठनपाठनम् इंग्लैण्ड् देशे अभवत्। अधिवक्ता अर्थात वकील। गांधी जी पेशे से एक वकील थे। महात्मा गान्धिनः जीवनात् अस्माभिः किं शिक्षणीयम्? महात्मा गान्धिनः जीवनात् अस्माभिः किं शिक्षणीयम्? महात्मा गान्धिनः जीवनात् अस्माभिः किं शिक्षणीयम्? तस्य जीवनात् अस्माभिः सत्यम्, अहिंसा, स्वदेशीयः मूलमन्त्रः च शिक्षणीयाः।
तस्य जीवनात् अस्माभिः सत्यम्, अहिंसा, स्वदेशीयः मूलमन्त्रः च शिक्षणीयाः। तस्य जीवनात् अस्माभिः सत्यम्, अहिंसा, स्वदेशीयं मूलमन्त्रं च शिक्षणीयम्। उनके जीवन से हमें सत्य, अहिंसा और स्वदेशी का मूल मंत्र सीखना चाहिए। तो चलिए क्यों ना आज हम सब भी गांधी जयंती के अवसर पर सत्य, अहिंसा, स्वदेशी के साथ साथ संस्कृत शिक्षण का भी संकल्प लें और अपने जीवन को सुंदर और सुसंस्कृत बनाने का प्रयास करें। आप देखते रहें वार्तावली। मुझे आज्ञा दें। नमस्कार, शुभमस्तु। कियता सारल्येन अस्माभिः एतत् सर्वं ज्ञातं। मन्ये भवान् जानाति यत् अहिंसा गुणस्तु धर्मस्य 10 लक्षणेष्वपि अन्यतमः परिगणितः। ऋचे प्राक्तन स्पर्धा विजेतुः नाम ज्ञातुं महद् औत्सुक्यं वर्तते। अहो, एवं खलु? नूनं हर्षस्य विषयोऽयं यत् विगत स्पर्धा गीतमवलम्ब्य नैके गीतानुवादाः प्राप्ताः अस्माभिः। तेषु गेयतानुकूल विशुद्धानुवादार्थम् अद्यतन विजेता वर्तते हरिभाऊ महोदयः। यावदेषा कली पुष्पतां विकसति त्वं प्रतीक्षां कुरु, त्वं प्रतीक्षां कुरु। सा प्रतीक्षा कथं सह्यते यस्त्वया व्याकुलोऽहं कृतो, त्वं प्रतीक्षां कुरु। प्यार में प्यार की भी इजाजत नहीं। प्रेम भावे यदा प्रियतमो वारिता, प्रेम भावे यदा प्रियतमो वारिता, सा उपेक्षा नहीं प्रणय वृत्ति प्रिये। मोदते मन्मनः स्वदुपालम्बने, तत्पुनः त्वं कुरु, त्वं प्रतीक्षां कुरु। सा प्रतीक्षा कथं सह्यते यस्त्वया व्याकुलोऽहं कृतो, व्याकुलोऽहं कृतो। महोदय, बहुशः वर्धापनानि भवता च अधिगम्यते चाय कॉफी पानार्थम उपयोगी उपायनमिदं। सम्प्रति आगामी स्पर्धा गीतं वर्तते नीलकमल चलचित्रस्य लोकविश्रुतं गीतं हे रोम रोम में बसने वाले राम। हे रोम रोम में बसने वाले राम, जगत के स्वामी हे अंतर्यामी, मैं तुझसे क्या मांगू, मैं तुझसे क्या मांगू। हे रोम रोम में बसने वाले राम। अस्य गीतस्य गेयतानुकूल विशुद्ध मौलिकानुवाद प्रेषणाय अन्तिमावधिः वर्तते अस्य मासस्य 12 दिनाङ्कः। विजेतुर्नामोद्घोषणं 17 दिनाङ्के भविष्यति। भवतां प्रतिक्रियाः अस्मत्कृते प्रोत्साहनरूपाः सिद्ध्यन्ति। तरुणभारतीयः कथयति, संस्कृतवार्तावली अयं कार्यक्रमः अतीव रोचकः ज्ञानवर्धकश्चास्ति। प्रथम अंकात् अहं नित्यं वार्तावलीं पश्यामि। दिलीप गोड्से विज्ञापयति, संस्कृतभाषां प्रति अभिरुचिवर्धनाय
अपेक्षितानां सकल कार्यक्रमाणां समन्वयपूर्वकं विनिर्मीयमाणा वार्तावली मनोरञ्जनकरी, बोधप्रदा, ज्ञानदायिनी वर्तते। कार्यक्रमम् एनम् अवलोकयितुं वयम् उत्कण्ठया शनिवासरं प्रतीक्षामहे। परमेश्वर प्रधानः ब्रूते अद्यतन वार्तावली कार्यक्रमः अतीव समीचीनः आसीत्। एतद् दृष्ट्वा संस्कृताय बालकानां रुचिः वर्धते। आनन्दमोहनः सूचयति, देववाण्या संस्कृतभाषायां हिन्दी चलच्चित्रगीतानाम् अनुवादः मोदकरः प्रतीयते। तथापि मौलिकहिन्दीगीतानि संस्कृते पुनर्ध्वनिचित्राङ्कीक्रियन्ते चेत् तद्हि अधिकतर रुचिकरं सेत्स्यति इति मे मतम्। पुष्कल कश्यपः अभिधत्ते, डीडी न्यूज़ वाहिन्यां संस्कृतभाषाभिवर्धन विषयकः भवतामेषः कार्यक्रमः प्रशस्योऽस्ति। सपरिवारम् अहम् अस्य नियमित दर्शकः। सूचना प्रसारण मन्त्रालयः अपि एतदर्थं श्लाघ्यतां भजते। इत्थमेव आयत्यामपि भवन्तः प्रतिक्रियाः प्रेषयन्तु। एतदर्थम् अस्माकम् अन्तर्जालीय सङ्केतः विद्यते ddnews4sanskrit@gmail.com। ट्विटर माध्यमीयम् अस्मदीय नूतन सम्पर्कं सोत्साहम् उपयुज्यते इति तु महतः हर्षस्य विषयोऽस्ति। इदानीं च अस्य अङ्कस्य समापनवेला सम्प्राप्ता। वार्तावल्याः प्रत्येकमपि अङ्कस्य पुनः प्रसारणं तदनु बुधवासरे अपराह्ने 3:30 सम्पद्यते। अधुना च अभीष्टचिन्तनमस्तु। सर्वेभ्यः नमस्कारः।